नमो नमः नमस्कारः। अद्य अस्मिन् फेसबुक् पटले वैदिकशिक्षापरम्परा कीदृशी आसीत्, वर्तमानशिक्षापरम्परा कीदृशी अस्ति, अस्मिन् सन्दर्भे अहं किञ्चित् वक्तुम् इच्छामि। मान्याः, प्रप्रथमं वैदिककाले, प्राचीनकाले, पुराकाले कीदृशी शिक्षणव्यवस्था आसीत्, अस्मिन् सन्दर्भे अहं किञ्चित् वदामि। तत्र गुरुकुलानि अथवा शिक्षणस्थलानि कुत्र भवन्ति, कीदृशेषु स्थलेषु, तत्र प्रयोजनं किं भवति, छात्रस्य अवस्था का भवति इत्यादि विषयाः सन्ति। प्रथमं गुरुकुलं कुत्र कुत्र भवति। अस्मिन् सन्दर्भे प्रायः नदीतीरेषु गुरुकुलानि भवन्ति, निर्जनस्थलेषु गुहासु गुरुकुलानि भवन्ति, ऋषि आश्रमेषु गुरुकुलानि भवन्ति, अरण्येषु गुरुकुलानि भवन्ति। सामान्यरूपेण कथिते सति यत्र जनानाम् आवागमनं न भवति अथवा जनाः न्यूनाः गच्छन्ति आगच्छन्ति, तादृशस्थलेषु एव गुरुकुलानि भवन्ति। इदानीं गुरुकुले के गच्छन्ति पठितुं? तत्र गुरुकुले अध्ययनार्थं पञ्चवर्षाधिकाः बालाः गच्छन्ति। तत्र बालकानां पठनस्य प्रवृत्तिः, चिन्तनं, पठित्वा अग्रे किं करिष्यन्ति, तेषाम् उद्देश्यं किं भविष्यति इत्यादि विषयाः तत्रत्य शिक्षकाः एव निर्धारयन्ति। तत्र माता अथवा पिता एवं न वदति भवान् शिक्षकः एव भविष्यति अथवा भवान् चिकित्सकः एव भविष्यति इत्यादि विषयाः गुरूणाम् उपरि भवति। गुरवः तत्र पश्यन्ति बालकस्य मानसिकस्थितिः कीदृशी अस्ति, तस्य चिन्तनप्रक्रिया कीदृशी अस्ति, तस्य शारीरिक इच्छा कीदृशी अस्ति, तथा एव तं पाठयित्वा तस्मै प्रेरणां प्रदाय तत्र प्रेषयन्ति, तस्मिन् कार्ये नियोजयन्ति। इदानीं तत्र गुरुकुलेषु छात्राः गत्वा नियमपुरुषर अध्ययनं कुर्वन्ति। तत्र भिन्नभिन्नगुरुकुलेषु गमनस्य आवश्यकता न भवति। 5 वर्षानन्तरं यदा बालकाः गुरुकुलं गच्छन्ति तत्रैव निरन्तरम् अध्ययनं कुर्वन्ति। 25 वर्षपर्यन्तं तत्र अध्ययनं कृत्वा ततः गृहम् आगच्छन्ति, इत्युक्ते गृहस्थ आश्रमं प्रति आगच्छन्ति। किन्तु सम्पूर्ण अध्ययनं तत्रैव गुरुकुले एव कुर्वन्ति। गुरुकुले शिक्षकाः एव तेषां पितरौ भवतः। शिक्षकाः एव श्रद्धया पाठयन्ति, लालयन्ति, प्रेरयन्ति, अग्रे इतोपि किं करणीयम् इत्यादि विषयान् बोधयन्ति। एतत् सर्वं दृष्ट्वा कः चिकित्सकः भविष्यति, कः लेखकः भविष्यति, कः अध्यापकः भविष्यति, कः योद्धा भविष्यति, कः सैनिकः भविष्यति, कः वैज्ञानिकः भविष्यति इत्यादि प्रेरणां शिक्षकाः एव प्रयच्छन्ति। तत्र प्रायः ते शिक्षकाः सन्यासिनः अथवा गुरवः अथवा ब्रह्मचारिणः एव भवन्ति। ते निरन्तरं छात्रान् पाठयन्ति। तत्र धनिकपुत्राणां निर्धनपुत्राणां तथा भेदभावः न आसीत्। सर्वेपि एकसार्धं मिलित्वा अध्ययनं कुर्वन्ति। सर्वेपि एकसार्धं मिलित्वा भोजनं कुर्वन्ति। किन्तु तस्मिन् समये क्वारण्टैन् इति व्यवस्था आसीत्। इत्युक्ते
कस्यापि निरर्थक स्पर्शं कश्चनपि न करोति। भोजनं सर्वे पृथक् पृथक् कुर्वन्ति। भोजन समये एकस्य स्पर्शः अपरः न करोति। यज्ञोपवीतं धारयन्ति। प्रातः काले ब्रह्ममुहूर्ते जागरणं कृत्वा संध्यावन्दनादिकं कृत्वा एव अध्ययनं कुर्वन्ति। प्रायः गुरुकुलेषु वेदाध्ययनम् अनिवार्यं भवति। वेदाध्ययनं कृत्वा एव अग्रे उपनिषद इत्यादि शास्त्राणाम् अध्ययनं कुर्वन्ति। व्याकरणशास्त्रस्य अध्ययनं कुर्वन्ति। इत्यादीनाम् अध्ययनं कृत्वा एव ते समाजम् आगत्य पुनः समाजस्य संरक्षकाः, समाजस्य दायित्वं निर्वहन्ति। समाजे कथं जनानां कल्याणं करणीयं, समाजे कथं जनाः सुखरूपेण यापनं कुर्युः, समाजे कथं जनाः प्रेरणां प्राप्य सामाजिकं कार्यं कुर्युः इत्यादि विषयान् ज्ञात्वा ते समाजं गत्वा सर्वान् प्रेरयन्ति। तेषाम् अध्ययनं केवलं जीविकायापनम् एव न आसीत्, अपितु राष्ट्रस्य हितं कथं, राष्ट्रस्य चिन्तनं कथं, राष्ट्रस्य विकासाय अस्माकं दायित्वं किम् इत्यादि तेषां कार्यं भवति। तथा अतः एव उक्तं तत्र आसीत्, अध्ययनं कृत्वा एव सर्वविधं कार्यं करणीयं। तत्र उक्तमासीत् यत् स्वाध्यायान् मा प्रमद इत्युक्ते स्वाध्यायं निरन्तरं करणीयं, स्वाध्यायात् वञ्चितः मा भवतु इत्यादि विषयाः आसन्। अतः निरन्तरं जन्मकालानन्तरं मृत्युपर्यन्तम् अध्ययनस्य एका प्रक्रिया आसीत्। एवं न आसीत् यत् गृहस्थाश्रमम् आगत्य अध्ययनं त्यजन्तु। न, अध्ययनस्य परम्परा अग्रेपि आसीत्। निरन्तरम् अध्ययनं करणीयम् इति व्यवस्था आसीत्। तत्रत्य वातावरणं बहु शान्तिप्रदं भवति स्म। तत्र सर्वे सहजरूपेण कार्यं कुर्वन्ति। सम्पूर्ण आश्रमस्य गुरुकुलस्य च वातावरणं शुद्धं भवति। आश्रमम् अथवा गुरुकुलं परितः वृक्षाः लताः भवन्ति। सर्वतः तत्रत्य छात्राः तथा च तत्र अरण्यजन्तवः, पशवः, चटकाः इत्यादयः भ्रमणं कुर्वन्ति। परस्परं मिलित्वा आनन्देन प्रसन्नाः भवन्ति। तत्र कस्यापि एकस्य पशोः अपरेण शत्रुता न भवति स्म। तत्र खगाः अपि भवन्ति, मयूराः अपि भवन्ति, शुनकाः अपि भवन्ति, गजाः अपि। सर्वेपि मिलित्वा परस्परं भ्रमणं कुर्वन्ति। छात्राः अपि प्रेम्णा अध्ययनं कृत्वा तान् सर्वान् लालयन्ति स्म इत्यादि। एवम् अध्ययनं कृत्वा यदा अध्ययने तेषां प्रौढता भवति, गुरुः तान् प्रेरयति। इदानीं भवतः अध्ययनं सुदृढं भवति। भवान् स्वयम् अध्ययनं कर्तुं शक्नोति। भवतः अग्रिमयोजना देशस्य, राष्ट्रस्य हितं कथं भवेत् इत्यादि विषयान् चिन्तयन्ति, प्रेरयन्ति, बोधयन्ति। ते अपि अवगत्य कथं वयं राष्ट्रस्य, समाजस्य, देशस्य संरक्षणं कर्तुं शक्नुमः इत्यादि विषयान् चिन्तयन्ति। पुनः ते ततः समाजम् आगत्य स्वकार्यारम्भं कुर्वन्ति। देशसेवां, राष्ट्रसेवां च कुर्वन्ति।
पुनः एषा गुरुकुलपरम्परा। अत्र इतोपि बहवः विषयाः सन्ति, किन्तु इदानीम् अहम् एतानेव विषयान् स्वीकृतवान्। केवलं ते एकस्मिन् एव गुरुकुले अध्ययनं कृत्वा स्वकार्यक्षेत्रं गच्छन्ति। इदानीम् आधुनिकशिक्षणव्यवस्था कीदृशी तस्य उपरि किञ्चित् वदामि। अत्र उभयोर् स्पर्शदोषविषये अहं किञ्चित् चिन्तनं कृतवान् अस्मि। यथा तत्र क्वारण्टैन् शब्दस्य किञ्चित् मया प्रयोगः कृतः आसीत्। तस्मिन् काले भोजन इत्यादि व्यवस्थायां सर्वे भोजनसमये एकः द्वितीयस्य स्पर्शं न करोति, पूजासमये एकः द्वितीयस्य स्पर्शं न करोति। अत्र कथनस्य अभिप्रायः भेदभावः न आसीत्। सुनि चैव स्वपाके च पंडिताः समदर्शिनः। कथनस्य अभिप्रायः सुनि सुनके चाण्डाले सर्वत्र प्राणाः सन्ति, तत्र पंडिताः समदर्शिनः। किन्तु प्राणाः तु सन्ति, तस्य कथनम् एवं नासीत्, नास्ति, न भविष्यति। शुनकेन सह भोजनं कश्चन कुर्यात् इति पापकार्यम्। एतदेव विषाणु आगमनस्य एकः प्रकारः, संक्रमणस्य एकः विधिः। अतः स्पर्शः मा भवेत् इत्यादि विषयाः तस्मिन् काले आसन्। अतः भोजन पूजा काले कस्यापि स्पर्शः न करणीयः। अत्र रागद्वेषः भेदभावः न आसीत्, न अस्ति। तत्र नियमः संक्रमण इत्यादीनां प्रवेशः मा भवेत्, एतदर्थम्। इदानीम् आधुनिकशिक्षणपरम्परायाः के नियमाः, कथं शिक्षणपरम्परा भवति, एतेषां प्रयोगम्। सम्प्रति प्राथमिकशिक्षा व्यवस्था भवति। यदा बालः बहु लघु भवति तदा एव माता तं प्रेरयति, भवान् वैज्ञानिकः भवतु, भवान् चिकित्सकः भवतु, भवान् अधिवक्ता भवतु, भवान् न्यायकर्ता भवतु, भवान् इत्यादि, भवान् अस्मिन् क्षेत्रे गच्छतु। माता अथवा पिता जन्मानन्तरं कदाचित् यदा बालः तस्य पदस्य विषये अपि न जानाति, तस्मिन् समये एव तस्मै बहु सम्यक्तया प्रेरणां प्रदाय विद्यालयं प्रेषयन्ति। प्राथमिकी शिक्षा भवति। प्राथमिकी शिक्षा यत्र भवति कदाचित् तत्रैव माध्यमिकी शिक्षा न भवति। सः बारं विद्यालयं परिवर्तयति, इत्युक्ते शिक्षणस्थलं परिवर्तयति। शिक्षणस्थल परिवर्तिते सति शिक्षकाणां मानसिक स्थितिः तत्रत्य कीदृशी आसीत्, अपरस्य शिक्षकाणां मानसिक स्थितिः कीदृशी अस्ति इत्यादीनां विषयाणामपि भेदः भवति। अतः एषः शिक्षणव्यवस्था भिन्ना, सा शिक्षणप्रक्रिया भिन्ना। निरन्तरम् एकस्मिन् स्थले एव तत्र अध्ययनं भवति। अत्र प्राथमिकीं शिक्षां सम्प्राप्य सः माध्यमिकशिक्षायै अन्यं विद्यालयं गच्छति। तत्र सः तं विद्यालयं सम्प्राप्य तत्र अध्ययनं करोति। पुनः तत्रापि अध्ययनस्य एकः प्रकारः भवति। तत्र अध्ययनं करोति, पुनः शिक्षकः भवति, भवतः रुचिः अस्मिन् क्षेत्रे अस्ति, माता वदति न भवान् अस्मिन् क्षेत्रे गच्छतु। तस्य बालकस्य रुचिः अन्यत्र भवति, किन्तु तस्य स्वस्य एव निर्णयः निर्णायकरूपेण न तिष्ठति। एषा समस्या बारं तस्य बालकस्य जीवने आगच्छति। तदपि यदा सः केवलं 14 अथवा 15 वर्षीयः भवति। पुनः माध्यमिकीं शिक्षां सम्प्राप्य सः अग्रिमं महाविद्यालयं, विश्वविद्यालयम् इत्यादिषु स्थलेषु गच्छति। IIT, NIT, मेडिकल साइंस इत्यादिषु स्थलेषु सः महाविद्यालयं च गच्छति।
तत्रापि सः विश्वविद्यालयं गत्वा तत्र अध्ययनं करोति। तदर्थं देशे विदेशे अन्यत्र यत्र कुत्रापि तस्य अध्ययनस्य इच्छा भवति, तत्र सः अध्ययनार्थं गच्छति। किन्तु तत्र तस्य अध्ययनकाले तस्य जीवनस्य यत् सकारात्मकं चिन्तनं भवति, यद् ईश्वरेण संयोजनं भवति, वेदं पठित्वा अथवा स्वाध्यायान् मा प्रमदः। स्वाध्यायो नाम स्वकीयस्य अध्ययनस्य यत् मूलभूतम् अध्ययनम् अस्ति, तत् अध्ययनं मा त्यजतु, एतस्य निर्देशनं कश्चनपि न ददाति। भवतः मूलं किं, भवतः मूल्य शान्तिशिक्षा मूल्यं किं, तद् मूल्यं सः न पठति, अन्यत् सर्वं पठति। अतः तद् ईश्वरः कः, ईश्वरं प्रति वयं कथं श्रद्धाम् अर्पयामः, अथवा अस्माकं भोजन व्यवस्था कीदृशी भवेत्, अस्माकं स्पर्शास्पर्शदोषः अस्ति न वा, अथवा एषः दोषः कः। सामान्यरूपेण सम्प्रति अहं कुत्रापि गत्वा वदामि, एवं भोजनकाले जलस्यपि अपरः स्पर्शं करोति चेत् तद् अवशिष्टं जलं, तदा जनाः हसन्ति, कथम् अवशिष्टम् अभवत्, कथं तत्र तत्तु तु शुद्धमेव, किन्तु एवं न। अतः यदा भोजनसमये एकसार्धम् एकस्यामेव स्थालिकायां भोजनम् आरब्धम्, एकसार्धम् एव तेन एव हस्तेन हस्तप्रक्षालनं विना अपि भोजनम् आरब्धं, केवलं किमपि लिक्विड् संस्थाप्य एव तद् चिन्तनं यत् विषाणुः नष्टः इति कृत्वा भोजनम् आरब्धं, तदारभ्य एव संक्रमणस्य एकः क्रमः अपि आरब्धः। संक्रमणं येन एव प्रकारेण अवशिष्टभोजनेन निरर्थक स्पर्शनेन, यस्य स्पर्शः यदा न करणीयः तदा तस्मिन् समये अपि तस्य निरर्थकं स्पर्शं कृत्वा तद् संक्रमणम् आगच्छति। अनेन प्रकारेण सः विश्वविद्यालयं गत्वा अध्ययनं करोति, तदनन्तरमपि कम्पिटिशन् परीक्षा इत्यादिषु यं क्षेत्रं गन्तुम् इच्छति तस्य क्षेत्रस्य परीक्षां लिखित्वा, यथा IPS निमित्तम् IAS परीक्षां लिखति, हायर एजुकेशन शिक्षायां गन्तुं सः नेट JRF परीक्षां लिखति, PhD करोति, शोधकार्यं करोति, तथा च कार्यालयेषु कार्यनिमित्तं CCC अथवा SSC इत्यादीनां परीक्षां लिखति, पुलिस निमित्तं भिन्न परीक्षां लिखति। एवं अनेन प्रकारेण भिन्न भिन्न क्षेत्रं गन्तुं सः भिन्न भिन्न परीक्षां लिखित्वा सः स्वकार्यक्षेत्रं गच्छति। सः बाल्यकालादेव 25 वर्षपर्यन्तं तथा मानसिकरूपेण व्यस्तः भवति, स्ट्रेस् भवति, मनोतन्यता मानसिक तथा तस्य वेदना भवति, तस्य जीवने स्वस्य जीवनस्य भौतिक विकासस्य एव चिन्तनम् आगच्छति, देशस्य चिन्तनं कथं करणीयम् इत्यादि विषयाः अपि भवन्ति, किन्तु तस्य मस्तिष्के तस्य तथा भारः भवति सर्वं, यदा यस्य समाचारः न पठनीयः, यथा गुरुकुले एतत् सामाजिकं तदा न अनन्तकाले एव अस्ति, किन्तु इदानीम् अत्र अस्यां व्यवस्थायां सः आरम्भकालतः व्यवस्थां पश्यति, सर्वकारं पश्यति, मीडिया जनान् पश्यति, तदा तस्य एका स्वकीयधारणा भवति, तां धारणाम् अधिकृत्य एव सः अग्रे गत्वा यत् पदं प्राप्नोति तत् पदं सम्प्राप्य सः तथैव निर्णयं करोति, यत् तस्य मानसिक इच्छा, मानसिक शक्तिः, मानसिक प्रक्रिया भवति, यत् सः चिन्तनं वारंवारं कृतवान् अस्ति, तस्य स्पष्ट विवेकः, तस्य कालस्य कीदृशः विवेकः, तदा सः निर्णयं न करोति।
पूर्वग्रहरूपेण कदाचित् बहुकालपर्यन्तं सः तस्य समुदायस्य तस्य क्षेत्रस्य विषये तथा श्रुतवान् अस्ति, दृष्टवान् अस्ति, पश्यन् अस्ति, तथैव यः आगतवान् तस्यापि क्रियाकलापः अस्ति, अतः तस्य निर्णयः तथा भवति। अतः इदानीम् अनेन प्रकारेण बालाः अध्ययनं कृत्वा देशस्य, समाजस्य, स्वस्य परिवारस्य, विश्वस्य संरक्षणं कुर्वन्ति। किन्तु अत्र महती समस्या अस्ति। एतेषु विषयेषु कथं विचारः करणीयः, कथम् एतेषां संरक्षणं करणीयम् इत्यादि पाठाः अपि अधिकाः सन्ति। किन्तु सर्वविधशिक्षणेषु प्रकृतेः रक्षणं कथं करणीयम् इति पाठः न भवति। प्रकृतिः संरक्षिता भवेत् इति अध्ययनं सर्वत्र न भवति। अतः एकः सामान्यविचारः जनाः ततः दूरे गच्छन्ति, तद् इग्नोर् कुर्वन्ति। प्रकृतेः संरक्षणविषये जनानां चिन्तनं न भवति। येन अस्माकं जीवने एका महती समस्या आगच्छति। वस्तुतः एषा शिक्षणव्यवस्था असमीचीना इति अहं न वदामि। एषा शिक्षणव्यवस्था अपि श्रेष्ठा अस्ति। सा शिक्षणव्यवस्था अपि श्रेष्ठा, महत्श्रेष्ठा च आसीत्। किन्तु इदानीं तादृशस्यैव गुरुकुलस्य निर्माणं कृत्वा शिक्षणं दातव्यम् अस्ति इति चिन्तनं कश्चन करोति, तथैव शिक्षणं प्रददाति, तर्हि एकं विशिष्टं कार्यं भविष्यति। अतः गुरुकुलानां ये छात्राः भवन्ति तेषाम् एका विशिष्टकला भवति, एका विशिष्टा कला भवति, विशिष्टं चिन्तनं भवति, श्रेष्ठं कार्यं भवति। सम्प्रति अपि कश्चन यदि अस्मिन् विषये शोधकार्यं कर्तुम् इच्छति तर्हि कर्तुं शक्नोति। ये गुरुकुलेषु छात्राः पठितवन्तः अथवा ये आधुनिकविद्यालयेषु छात्राः पठितवन्तः अथवा पठन्तः सन्ति, तेषाम् एकं रिसर्च कार्यं भवेत्, शोधकार्यं भवेत्। उभयोः शक्तिः, बुद्धिः सर्वेषां समाना। बुद्धिलब्धिः तु सर्वेषां भिन्ना भिन्ना यथा बुद्धिः। यतोहि यदा वृष्टिः भवति, समुद्रे अपि वृष्टिः भवति, नद्यामपि वृष्टिः भवति। कश्चन चषकं संस्थाप्य तत्र उपविष्टः अस्ति, तत्रापि वृष्टिः। यथा पात्रं तथा जलं, तथैव सर्वेषां मस्तिष्कं, बुद्धिः। किन्तु ग्रहणशक्तिः, चिन्तनं, सकारात्मकं चिन्तनं, नकारात्मकं चिन्तनं, तस्य अध्ययनेन, तस्य नियोजनेन, तस्य कार्यप्रणाल्या, तस्य वातावरणेन एव भवति। बुद्धिः अधिका न्यूना भवितुमर्हति, किन्तु तस्य चिन्तनं, तस्य यस्मिन् वातावरणे तस्य वासः अस्ति, निवासः अस्ति, यत् कार्यं करोति तदाधारीकृत्य एव भवति। अतः चिन्तनस्य एका विशिष्टकला या अस्ति अथवा आसीत्, सा कला गुरुकुलेषु एव आसीत्। अतः अस्माभिः गुरुकुलपरम्परायाः अध्ययनविषये सम्प्रति पुनः ध्यानं दातव्यम् अस्ति। यदि गुरुकुलेषु कश्चन पठति तर्हि राष्ट्रस्य, देशस्य, परिवारस्य अपि कथं संरक्षणं करणीयम् इति सः अधिकं चिन्तयति। एतद्देशप्रसूतस्य सकाशादग्रजन्मनः स्वं चरित्रं शिक्षेरन् पृथिव्यां सर्वमानवाः। एतद्देशप्रसूतस्य इत्यादि विषयाणां तस्य चिन्तनं भवति। पुनः माता भूमिः पुत्रोऽहं पृथिव्याः। माता भूमिः अस्ति, अहं पृथिव्याः पुत्रः। ऋग्वेदस्य अयं मन्त्रः अस्ति। माता भूमिः पुत्रोऽहं पृथिव्याः। माता भूमिः अस्ति, अहं पुत्रः अस्मि पृथिव्याः। तो मम एते बान्धवाः सन्ति, के ये केऽपि पृथिव्यां सन्ति। तत्र मानवाः एव न, तत्र ये बान्धवाः सन्ति, वृक्षः, पर्वतः, नद्यः, सरोवराः, भगिन्यः बान्धवाः।
तो अत्र एषा धारणा न एतेषामपि संरक्षणं यदा माता भूमिः अस्ति एते मम एव सहोदराः मम एव बान्धवाः तर्हि एतेषां सर्वेषां संरक्षणस्य दायित्वं कस्य उपरि मम उपरि तर्हि सर्वेषां संरक्षणं मया करणीयं यदि एवं धारणा भवति तर्हि प्रकृतेः संरक्षणं निश्चयेन भविष्यति तथा प्रकृतिः संरक्षिता भविष्यति तर्हि अस्माकं चिन्तनं संरक्षितं भविष्यति सकारात्मकं चिन्तनम् आगमिष्यति इत्यादीनां चिन्तनेन अस्माकम् ऊर्जाशक्तिः वर्धिता भविष्यति अग्रिम अस्माकं ये परम्परा ये वंशः सर्वं श्रेष्ठतां गमिष्यति इत्यादि विषयाः सन्ति तथा अत्रैव यथा उक्तं किं किं न साधयति कल्पतरेव विद्या विज्ञाने धातु विद्या शब्दः सामान्यरूपेण इदानीं सायन्स् पठति कश्चन मैथ् पठति कश्चन यत् किमपि पठति सर्वं एषः विद्वान् अस्ति विद्वान् शब्दः इदानीं सर्वत्र रूढ अस्ति विद्वान् किन्तु किं किं न साधयति कल्पतरेव विद्या तो मैथ् इत्युक्ते अर्थशास्त्रस्य सम्यक् अध्ययनं करोति किं किं न साधयति कल्पतरेव विद्या तस्य अध्ययनेन सः स्वसमाजस्य स्वराष्ट्रस्य विकासं करोति अतः अनेन एव प्रकारेण विद्याधनं सर्वधनप्रधानं विद्या एव सर्वधनप्रधानमस्ति विद्या एव सर्वं सः साधयितुं शक्नोति राष्ट्रस्य विकासं देशस्य विकासं समाजस्य विकासं सम्यक् रूपेण कर्तुं प्रभवति पुनः रम्या रामायणी कथा इदानीम् एतदर्थं मया उच्यते प्रायः सर्वे रामायणं पठन्तः सन्ति पश्यन्तः सन्ति तो अस्माकं अध्ययनसमये इतिहासः पठनीयः इतिहासेषु रामस्य इतिहासः भगवतः श्रीरामस्य इतिहासः पठनीयः बहुवारं मया उक्तमस्ति न राज्यं न च राजासीत् न दण्ड्यो न च दाण्डिकः धर्मेणैव प्रजाः सर्वाः व्यवहरन्ति परस्परं रामराज्यं तादृशं राज्यम् आसीत् यदि कश्चन वदति मम काले रामराज्यम् अस्ति तो तस्य मूर्खता अस्ति यतोहि रामराज्ये वाल्मीकि कविना लिखितमस्ति न राज्यं न च तत् न राज्यम् आसीत् न राजा आसीत् न दण्डदाता आसीत् न दण्डस्वीकर्ता आसीत् कश्चन दण्डं ददाति न प्राप्नोति धर्मेणैव प्रजाः सर्वाः धर्मेण एव सर्वे प्रसन्नाः भवन्ति कार्यं कुर्वन्ति तैव सः धर्मः आसीत् इदानीमपि सः धर्मः आचरणीयः धर्मेण कार्यं कुर्वन्ति चेत् तर्हि रामराज्यं किन्तु रामराज्यं तथा भवेत् यत्र कश्चन अपि पापकार्यं मा कुर्यात् कश्चन अपि पापी मा भवेत् कश्चन मद्यपानं न कुर्यात् इदानीं तु मद्यपानार्थं यदि सर्वकारः प्रेरयति कथं राज्यम् अत्र अन्याश्रयदोषः भविष्यति हास्यास्पदमपि भविष्यति कश्चन वदति रामराज्यमस्ति पुनः वदति मद्यपानं करोतु तर्हि रामराज्यं मद्यपानम् अनयोः व्यङ्ग्यात्मकः विषयः भविष्यति अतः एवम् अनेन प्रकारेण तो अद्य मया अस्य आधुनिकशिक्षायाः तथा च गुरुकुल शिक्षायाः अथवा प्राच्यशिक्षायाः कीदृशी व्यवस्था आसीत् एतेषां विषये उक्तमस्ति अतः अनेन एव प्रकारेण चिन्तनं कृत्वा कथम् अध्ययनं करणीयम् अस्माकम् आधुनिकशिक्षायां गुरुकुलस्य केचन विषयाः भवेयुः